अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः। अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः। अहो बत महत्पापं अहो बत महत्पापं अहो बत महत्पापं अहो बत अहो बत अहो बत महत्पापं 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 अहो बत महत्पापं अहो बत महत्पापं अहो बत महत्पापं कर्तुं व्यवसिता वयं कर्तुं व्यवसिता वयं कर्तुं व्यवसिता वयं कर्तुं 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 व्यवसिता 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 वयं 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 कर्तुं व्यवसिता वयं कर्तुं व्यवसिता वयं कर्तुं व्यवसिता वयं अहो बत महत्पापं कर्तुं व्यवसिता वयं अहो बत महत्पापं कर्तुं व्यवसिता वयं अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन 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 यद्राज्य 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 सुख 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 लोभेन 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 यद्राज्यसुखलोभेन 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 हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः हन्तुं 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 स्वजन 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 मुद्यताः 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 हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः।